श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन् नूतिभिः सीदसाधनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ओम्। प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्जितं भगमुग्रगुं हुवेम प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधर्ता आर्द्रश्चित्यं मन्यमानस्तुरश्चिद् राजा चिद्यं भगं वत्सेप्या भगप्रणेधर्भगः सत्यराधः भगेमान् धियमुदवदधन्नः भगप्रणोजनय गोभिरश्वैः भगप्रणृवन्तस्यामा उतेदानीं भगवन्तस्यामा उत प्रवित्व उत मध्ये अन्ना उदोदिता भगवन् सूर्यस्य वयं देवानागुं सुमतौ स्यामा भग एव भगवागुम् अस्तु देवा तेन वयं भगवन्तस्यामा त्वं त्वा भगत्सर्वजित्यो हवीमि क्षणो भगपुरहेता भवेह समद्भरा योषशो नमन्ता तदिक्रावे वृषशये पदाय अर्वाचीर्णं वसुविधं भगन्नः रथमिवाक्ष्वा वाशिन आवहन्तु अश्वावतीर्गौमतीर्न उषासः वीरमतीर्सदमुच्छन्तु भद्राः कृदन्दुहानागुं विश्वदप्रपीणाः यूयं पादस्वस्तिभिस्तदानः यो मा आग्नेर्भागिरगुं शन्तमता भागुं चिकीर्षति अभागमग्नेतं कुरु मामग्नेर्भागिनं कुरु योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपद आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति
आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनम् वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनम् वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनम् वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यत् संवत्सरस्यायतनम् वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद यो मायावम् प्रतिष्ठिताम् वेद प्रत्येव तिष्ठति आचार्यराजाय प्रसय्यदाहिने नमो वयम् वै श्रवणाय कुर्महे तमेकामान्यवकामाय वश्यम् रामेश्वरो वै श्रवणो ददातु उभयराय वै श्रवणाय महाराजाय नमः। न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशो परेण नागम् नीतम् गुहायाम् बिभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानविनिकृतात्मा सन्न्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात्मनिमुच्यन्ते सर्वे तस्हम् विपापम् परमेश्वभूतम् यत्पुण्डरीकम् भुरमध्यदग्गस्तम् तत्रापि दहनम् गगनम् दिशो गत्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वर प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः महेश्वर सहना भवतु सहनो भुनक्तो अवेह्यम् सर्वावै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः। श्रीगुरुभ्यो नमः। हरिः ओम्। पाहि गजानन दीनावना पाहि गजानन दीनावना सिन्दूरवदना कृतजन पालन पाहि गजानन दीनावना
शिरडी महादेवा देवा शिरडी महादेवा देवा शिरडी महादेवा त्रिपुर सुंदरी माँ अम्ब दया सागरी माँ
दया सागरी माँ ओ कृष्णा मुझे दर्श दिखाओ नंदलाला दया करो
करो भगवान बोलो गोपाल बोलो गोविंद बोलो गोपाल बोलो गोविंद बोलो गोपाल बोलो गोविंद बोलो गोपाल बोलो राम बोलो हरि राम बोलो हरि राम बोलो अल्लाह
चोरा यशोदा के बाद नवनीत चोर गोपाल चोरा यशोदा के बाद नवनीत चोर के बाद नवनीत चोर गोपाल शांति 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 समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।